हरि ओम ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयं नीళ్ళు తీసుకుంటాం ఇక్కడ ఉన్నాయి यस्यां हिरण्यं विन्देयं गामश्वं गुरुजानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां हंसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं दृप्तां दर्पयन्तीं अग्नेः स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उभयजुमां देवसखः कीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मराष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नदमे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्गरीषणीं नित्यपुष्टाङ्गरीषणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममाकूतिं वाचः सत्यमशीमहे अशूनागुं रूपमन्नस्य मयि श्रेयतां यशः कर्दमेन प्रजा भूता मयि सम्भवकर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनीं आपस्रजन्तु स्निग्धानि चिक्लीतवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यःकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह रां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् निन्देयं गुरुधानहम् दश्युतिः प्रयतो भूत्वा कुर्याद्राज्यमन्वहं श्रियः पञ्चदशक्तिं च श्रीकामः सततं च वेद आनन्दः कर्दमश्चैव दिग्लीत इति विश्वदाः हर्षयस्तेऽत्रयः पुत्राः स्वयं श्रीरेव देवता पद्मानने पद्मोरु पद्माक्षी पद्मसम्भवे ब्रह्मां भजस्य पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायि च गोदायि धनदायि महाधने धनं मे दुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्त्यश्वाजाविगोरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सौर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिबत वृद्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनीं न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रेयसोक्तं जपेत् सदा वर्षन्तु ते विभावरिदिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषोजहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायदाक्षेयं विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व व्यासा पद्मासनस्थां विपुलकटितटीं पद्मपत्रायदाक्षीं गम्भीरावर्तनाभिस्तनपर्णमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्तां महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् प्रतिपूरुषमेककपालान् निर्वपति जाता एव प्रजा रुद्रान् निरवदयते एकमतिरिक्तं जनिष्यमाणा एव प्रजा रुद्रान् निरवदयते
एककपाला भवन्ति एकथैव रुद्रं निरवदयते नाभिखारयति यदभिखारयेद् अन्तर्वचारिणं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्धि रुद्रस्य भागधेयम् इमान् दिशयन्ति येषा वै रुद्रस्य दिक् स्वायामेव दिशि रुद्रं निरवदयते रुद्रो वा अपशुकाय आहत्यैनातिष्ठत असौ ते पशुरिति निर्दिशद्यन्दिश्यात् यमेव द्वेष्टि तमस्मै पशुं निर्दिशति यदि न द्विष्यात् आखुस्ते पशुरिति ब्रूयात् न ग्राम्यान् पशोन्हिनस्ति नारण्यान् चतुष्पथे जुहोति एष वा अग्नीनां वड्डीशो नाम अग्निपत्येव जुहोति मध्यमेन पर्णेन जुहोति सृग्येष अथो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निरवदयते रुद्रो वा अपशुकाय आहत्यैनातिष्ठत असौ ते पशुरिति निर्दिशेद्यन्दिश्यात् यमेव द्वेष्टि तमस्मै पशुं निर्दिशति यदि न द्विष्यात् एष ते रुद्रभागः सहस्वस्राम्बिक एत्याह शरद्वा अस्याम्बिकः स्वसा तया वा एष हिनस्ति जगुं हिनस्ति तयैवैनगुं सह शमयति भेषजङ्गव इत्याह यावन्त एव ग्राम्याः पशवः तेभ्यो भेषजं करोति अपाम्बरुद्रमदिमहीत्याह आशिषमेवैतामाशास्ते त्र्यम्बकं यजामः इत्याह मृत्योर्मुक्षे यमामृतादिवा वै ददाह उत्किरन्ति भगस्य लेप्सन्ते मूते कृत्वा सदन्ति यथा जनं यते वसङ्करोति तादृगेव तद् एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तर्हित्यै प्रभ एतेस्मान् लोकाच्च वन्दे ये त्र्यम्बकैश्चरन्ति किं पंपेసి निप्पु किं पंपेసి ये त्र्यम्बकैश्चरन्ति आदित्यं चरं पुनरेत्य निर्भवति इयं वा अदितिः अस्यामेव प्रतिष्ठन्ति मूर्छालिल सविङ्गति मूर्छाल ओम नौरीरिषोमा वरादाः येन सपत्ना अपते भवन्विन्द्राग्निभ्यामुपबाधामहेतान् वसवो रुद्र आदित्य उपरि स्पृशं मोग्रं चेत्तरमधिराजमक्रन् अर्वाञ्चमिन्द्रममुतो हवामहे योगोजिद्धनचिदश्वजिद्यः इमन्नो यज्ञं विहवेजुषस्वास्य कुर्मो हरिवो मेदिनन्त्वा देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमोज्जन्दुहानाधेनुर्वागस्मानुपसुष्टुतैतोष्टदेवानि धनं पట్టుకొని కొట్టేసి అయం కొట్టి వదిలేసి లోపలికి వెళ్ళిపోతుంది మళ్ళీ కొట్టి అలాగే పట్టుకుని మళ్ళీ లేపు మళ్ళీ కొట్టాలి పగిలేదా కొట్టి పగలేదా కొట్టినాడు అయం ముహూర్తస్సు సుముహూర్తకాలే సూర్యాదీనాన్నవానాం గ్రహాణామత్యంతమద్భుతత్వశుభస్థాన శుభఫల ప్రాప్తిరస్తు ओम ध्रुवाद्यो ध्रुवा पृथिवी ध्रुवाद्यो ध्रुवा पृथिवी ध्रुवं विश्वमिदं जगतो ध्रुवं विश्वमिदं जगतो ध्रुवाः पर्वता इमे ध्रुवो राजा विशामयं ध्रुवो राजा विशामयं इहैव इधिमाव्यधिष्ठाः पर्वत इवाविजाजलिः इंद्र इवेह ध्रुवस्तिष्ठा इह राष्ट्रमुधारय अभितिष्ठवृतं यतः अधरे सन्तु शत्रवः इंद्र इव रुद्रादिष्ठा अपः क्षेत्राणि सञ्जयन् इंद्रेण पदीधरत् ध्रुवं ध्रुवेण हविषा तस्मै देवाधिब्रवन् अयं च ब्रह्मणस्पतिः अयं मुहूर्तः